శ్రీ గురుభ్యో నమః, శ్రీ మాత్రే నమః. దసరా నవరాత్రుల్లో రెండవ రోజు బ్రహ్మచారిణి దేవిని మనం పూజిస్తూ ఉంటాం. బ్రహ్మచారిణి దేవి మంత్రం చదవడం వల్ల జ్ఞానం మరియు భావ బలాన్ని పొందడానికే ఈ మంత్రాన్ని జపిస్తారు. అయితే ఈ బ్రహ్మచారిణి దేవి అనుగ్రహంతో మనం ఆ జ్ఞానాన్ని సంపాదించుకుని ఆ అమ్మని కొలుద్దాం. దధానాకర పద్మాభ్యామక్షమాలకమండలు దేవి ప్రసీదతు మయి బ్రహ్మచారిణ్యనుత్తమా. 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 दधाना करपद्माभ्यामक्षमालकमण्डलु देवि प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। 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 ॐ शान्तिः शान्तिः शान्तिः।